Chapter 17, Sloka 25. Tadityanabisanthaya, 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 Phalam yajnatapakriyaha, Phalam yajnatapakriyaha, Phalam yajnatapakriyaha, Tadityanabisanthaya, Phalam yajnatapakriyaha, तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः, तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः, तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः, तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः। दानक्रियाश्च विविधाः, दानक्रियाश्च विविधाः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः, क्रियन्ते मोक्षकाङ्क्षिभिः, क्रियन्ते मोक्षकाङ्क्षिभिः। दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः। तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः, दानक्रियाश्च विविधाः, क्रियन्ते मोक्षकाङ्क्षिभिः। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in Chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.